ओम श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अधुना अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते कण्ड्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीयपाठे अस्माभिः आदौ तावत् इरञ् ईर्ष्यायाम् इति धातुः पठितः। यः ञित् अदित् च तत्र हलि च इत्यनेन दीर्घे सति ईर्यति ईर्यते इत्यादीनि रूपाणि भवन्ति इति पठितं। ततः उषस् प्रभाति भावे इत्यस्य उषस्यति इत्यादीनि रूपाणि, वेदधौर्ते स्वप्ने च इत्यस्य वेद्यति इत्यादीनि रूपाणि, मेधः आशुग्रहे इत्यस्य मेधायति इत्यादीनि रूपाणि, कुशुभक्षेपे इत्यस्य कुशुभ्यति इत्यादीनि रूपाणि, मगधपरिवेष्टने नीचदास्ये इत्यन्ये इत्यस्य मगध्यति इत्यादीनि रूपाणि, तन्तसपम्पसदुःखे इत्यनयोः तन्तस्यति पम्पस्यति इत्यादीनि रूपाणि, सुखदुःखतत्क्रियायाम् इत्यस्य सुख्यति दुःख्यति इत्यादीनि रूपाणि, सुखं दुःखं चानुभवति इत्यर्थः इति तस्य अर्थः उक्तः। ततश्च सपरपूजायाम् इत्यस्य सपर्यति इत्यादीनि रूपाणि, आराकर्मणि इत्यस्य अरर्यति इत्यादीनि रूपाणि, भिषज चिकित्सायाम् इत्यस्य भिषज्यति इत्यादीनि रूपाणि, भिषणज् इत्यस्य उपसेवायाम् इत्यस्य भिषणज्यति इत्यादीनि रूपाणि, इषुध शरधारणे इत्यस्य इषुध्यति इत्यादीनि रूपाणि, चरणवर्णगतौ इत्यनयोः चरण्यति वरण्यति इत्यादीनि रूपाणि, चूरणचौर्ये इत्यस्य चूरण्यति इत्यादीनि रूपाणि, तोरणत्वरायाम् इत्यस्य तुरण्यति इत्यादीनि रूपाणि, भूरणधारणपोषणयोः इत्यस्य भूरण्यति इत्यादीनि रूपाणि, गद्गदवाक्स्खलने इत्यस्य गद्गद्यति इत्यादीनि रूपाणि, एला केला खेला विलासे इत्येतेषु धातुषु एला केला इत्यनयोः द्वयोः धात्वोः एलायति केलायति इत्यादीनि रूपाणि च अस्माभिः गते पाठे उक्तानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। आराकर्मणि इति आराप्रतोदः तत्करणं कर्म आराकर्म भिषज् चिकित्सायां जान्तोऽयं भिषज्यति इति एतावत्पर्यन्तः च भागः व्याख्यायाः अस्माकं क्रमे गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे कण्ड्वादिप्रकरणस्य द्वितीयः पाठः आसीत्। अधुना तावत् कण्ड्वादिप्रकरणस्य अस्मत्क्रमे तृतीय एष पाठः आरब्धो भवति। तत्र अग्रे विलासार्थकेषु खेला इति यः धातुः तस्य रूपाणि वदामः। खेलाय इति अत्र सार्वधातुक कण्ड्वादिभ्यो यक् इत्यनेन यगन्तः धातुः सिद्धः भवति, अतः अस्य रूपाणि कथयामः। तत्र लटि खेलायति खेलायतः खेलायन्ति खेलायसि खेलायथः खेलायथः खेलायामि खेलायावः खेलायामः लिटि खेलायाञ्चकार खेलायाञ्चक्रतुः खेलायाञ्चक्रुः खेलायाञ्चकर्थः खेलायाञ्चक्रतुः खेलायाञ्चक्र खेलायाञ्चकार खेलायाञ्चक्र खेलायाञ्चकृव खेलायाञ्चकृम भूरिटि खेलायां बभूव खेलायां बभूवतुः खेलायां बभूवुः खेलायां बभूविध खेलायां बभूवथुः खेलायां बभूव खेलायां बभूव खेलायां बभूविव खेलायां बभूविम असिलिटि खेलायामास खेलायामासतुः खेलायामासुः खेलायामासिथ खेलायामासतुः खेलायामास खेलायामास खेलायामासिव खेलायामासिम लुटि खेलायिता खेलायितारौ खेलायितारः खेलायितासि खेलायितास्थः खेलायितास्थ खेलायितास्मि खेलायितास्वः खेलायितास्मः लृटि खेलायिष्यति खेलायिष्यतः खेलायिष्यन्ति खेलायिष्यसि खेलायिष्यथः खेलायिष्यथ खेलायिष्यामि खेलायिष्यावः खेलायिष्यामः लोटि खेलायतु खेलायतात् खेलायतां खेलायन्तु खेलाय खेलायतात् खेलायतं खेलायत खेलायानि खेलायाव खेलायाम लङि अखेलायत् अखेलायताम् अखेलायन् अखेलायः अखेलायतम् अखेलायत अखेलायम् अखेलायाव अखेलायाम विधिनिङि खेलायेत् खेलायेतां खेलायेयुः खेलायेः खेलायेतं खेलायेत खेलायेयं खेलायेव खेलायेम आशिलिङि खेलाय्यात् खेलाय्यास्तां खेलाय्यासुः खेलाय्याः खेलाय्यास्तं खेलाय्यास्त खेलाय्यासं खेलाय्यास्व खेलाय्यास्म लृङि अखेलायीत अखेलायिष्टाम् क्षन्तवे अखेलायीत अखेलायिष्टाम् अखेलायिषुः अखेलायीः अखेलायिष्टम् अखेलायिष्ट अखेलायिषम् अखेलायिष्व अखेलायिष्म लृङि अखेलायिष्यत् अखेलायिष्यताम् अखेलायिष्यन् अखेलायिष्यः अखेलायिष्यतम् अखेलायिष्यत अखेलायिष्यम् अखेलायिष्याव अखेलायिष्याम अग्रे कथयति
इलेत्यन्ये केषाञ्चन मते इले इला इत्यपि भवति इति भावः सम्यक् तत्र कण्वादिभ्यो यकि सति इलाय इति धातुः सिद्धः भवति सनाद्यन्तधातुः अतः अत्र अस्य रूपाणि वदामः अर्थः स एव विलासार्थः ततः तत्र लटि इलायति इलायतः इलायन्ति इलायसि इलायथः इलायथ इलायामि इलायावः इलायामः लिटि इलायाञ्चकार इलायाञ्चक्रतुः इलायाञ्चक्रुः इलायाञ्चकर्थ इलायाञ्चकर्थुः इलायाञ्चक्र इलायाञ्चकार इलायाञ्चकृव इलायाञ्चकार इलायाञ्चकर इलायाञ्चकृव इलायाञ्चकृम भुविलिटि इलायां बभूव इलायां बभूवतुः इलायां बभूवुः इलायां बभूविथ इलायां बभूवथु इलायां बभूव इलायां बभूव इलायां बभूविव इलायां बभूविम असिलिटि इलायामास इलायामासतुः इलायामासुः इलायामासिथ इलायामासथुः इलायामास इलायामास इलायामासिव इलायामासिम लुटि इलायिता इलायितारो इलायितारः इलायितासि इलायितास्थः इलायितास्थ इलायितास्मि इलायितास्वः इलायितास्मः लुटि इलायिष्यति इलायिष्यतः इलायिष्यन्ति इलायिष्यसि इलायिष्यथः इलायिष्यथ इलायिष्यामि इलायिष्यावः इलायिष्यामः लोटि इलायतु इलायतात् इलायताम् इलायन्तु इलाय इलायतात् इलायतम् इलायत इलायानि इलायाव इलायामः लङि ऐलायत् ऐलायताम् ऐलायन् ऐलायः ऐलायतम् ऐलायत ऐलायम् ऐलायाव ऐलायाम विधिः इलायेत इलायेताम् इलायेयुः इलायेः इलायेतम् इलायेत इलायेयम् इलायेव इलायेम आशिलिङ् इलाय्यात् इलाय्यास्ताम् इलाय्यासुः इलाय्याः इलाय्यास्तम् इलाय्यास्त इलाय्यासम् इलाय्यास्व इलाय्यास्म लुङि ऐलायीत् ऐलायिष्टाम् ऐलायिषुः ऐलायीः ऐलायिष्टम् ऐलायिष्ट ऐलायिषम् ऐलायिष्व ऐलायिष्म लृङि ऐलायिष्यत् ऐलायिष्यताम् ऐलायिष्यन् ऐलायिष्यः ऐलायिष्यतम् ऐलायिष्यत ऐलायिष्यम् ऐलायिष्याव ऐलायिष्याम इति इमानि अत्र रूपाणि भवन्ति अग्रे लेखास्खलने च इति कथयति व्याख्याता अत्र कथयति लेखास्खलने च लेखायति अस्य रूपाणि आदौ वदामः आम् तत्र लेखायति लेखायतः लेखायन्ति लेखायसि लेखायर्थः लेखायथ लेखायामि लेखायावः लेखायामः क्रीनिटि लेखायाञ्चकार लेखायाञ्चक्रतुः लेखायाञ्चक्रुः लेखायाञ्चकर्थ लेखायाञ्चकृतुः लेखायाञ्चक्र लेखायाञ्चकार लेखायाञ्चक्र लेखायाञ्चकृव लेखायाञ्चकृम भुविलिटि लेखायां बभूव लेखायां बभूवतुः लेखायां बभूवुः लेखायां बभूविथ लेखायां बभूवथुः लेखायां बभूव लेखायां बभूव लेखायां बभूविव लेखायां बभूविम असिलिटि लेखायामास लेखायामासतुः लेखायामासुः लेखायामासिथ लेखायामासथुः लेखायामास लेखायामास लेखायामासिव लेखायामासिम लुटि लेखायिता लेखायितारो लेखायितारः लेखायितासि लेखायितास्थः लेखायितास्थ लेखायितास्मि लेखायितास्वः लेखायितास्मः लृटि लेखायिष्यति लेखायिष्यतः लेखायिष्यन्ति लेखायिष्यसि लेखायिष्यथः लेखायिष्यथः लेखायिष्यामि लेखायिष्यावः लेखायिष्यामः लोटि लेखायतु लेखायतात् लेखायतां लेखायन्तु लेखाय लेखायतात् लेखायतं लेखायत लेखायानि लेखायाव लेखायाम लङि अलेखायत् अलेखायताम् अलेखायन् अलेखायः अलेखायतम् अलेखायत अलेखायम् अलेखायाव अलेखायाम विधिलिङि लेखायेत् लेखायेतां लेखायेयुः लेखायेः लेखायेतं लेखायेत लेखायेयं लेखायेव लेखायेम आशिलिङि लेखाय्यात् लेखाय्यास्तान् लेखाय्यासुः लेखाय्याः लेखाय्यास्तन् लेखाय्यास्त लेखाय्यासं लेखाय्यास्व लेखाय्यास्म लुङि अलेखायीत् अलेखायिष्टाम् अलेखायिषुः अलेखायीः अलेखायिष्टम् अलेखायिष्ट अलेखायिषम् अलेखायिष्व अलेखायिष्म लृङि अलेखायिष्यत् अलेखायिष्यताम् अलेखायिष्यन् अलेखायिष्यः अलेखायिष्यतम् अलेखायिष्यत अलेखायिष्यम् अलेखायिष्याव अलेखायिष्याम सम्यक् अग्रे कथयति अदन्तोऽयमित्यन्ये लेख्यति इति उक्तं खलु व्याख्याता तत्र कथयति लेख्यति इति अदन्तात् यकि अतो लोपः इति कथयति समीचीनम् अस्तु ततः रूपाणि वदामः लेख्यति लेख्यतः लेख्यन्ति लेख्यसि लेख्यतः लेख्यतः लेख्यामि लेख्यावः लेख्यामः यस्य हलः इति स्मर्तव्यं लिडादिषु नाम आर्धधातुकेषु
तत्र लिटि क्री लिटि लेखाञ्चकार लेखाञ्चक्रतुः लेखाञ्चक्रुः लेखाञ्चकर्थ लेखाञ्चक्रतुः लेखाञ्चक्र लेखाञ्चकार लेखाञ्चक्र लेखाञ्चकृ लेखाञ्चक्रम भूलिटि लेखां बभूव लेखां बभूवतुः लेखां बभूवुः लेखां बभूविथ लेखां बभूवथुः लेखां बभूव लेखां बभूव लेखां बभूविव लेखां बभूविम असिलिटि लेखामास लेखामासतुः लेखामासुः लेखामासिथ लेखामासतुः लेखामास लेखामास लेखामासिव लेखामासिम लुटि लेखिता लेखितारो लेखितारः लेखितासि लेखितास्थः लेखितास्थः लेखितास्मि लेखितास्वः लेखितास्मः लृटि लेखिष्यति लेखिष्यतः लेखिष्यन्ति लेखिष्यसि लेखिष्यथः लेखिष्यथः लेखिष्यामि लेखिष्यावः लेखिष्यामः लोटि लेख्यतु लेख्यतात् लेख्यतां लेख्यन्तु लेख्य लेख्यतात् लेख्यतं लेख्यत लेख्यानि लेख्यावलेख्यामलङि अलेख्यत् अलेख्यताम् अलेख्यन् अलेख्यः अलेख्यतम् अलेख्यत अलेख्यम् अलेख्याव अलेख्याम विध्रिङि लेख्येत् लेख्यतां लेख्येयुः लेख्येः लेख्येतं लेख्येत लेख्येयं लेख्येव लेख्यम आशिलिङि लेख्यात् लेख्यास्तां लेख्यासुः लेख्याः लेख्यास्तं लेख्यास्त लेख्यासं लेख्यास्व लेख्यास्मनुङि अलेखीत् अलेखिष्टाम् अलेखिषुः अलेखीः अलेखिष्टम् अलेखिष्ट अलेखिषम् अलेखिष्व अलेखिष्मलृङि अलेखिष्यत् अलेखिष्यताम् अलेखिष्यन् अलेखिष्यः अलेखिष्यतम् अलेखिष्यत अलेखिष्यम् अलेखिष्याव अलेखिष्याम इति इमानि रूपाणि अत्र भवन्ति अग्रे धातुः वर्तते लिट अल्पकुत्सनयोः अल्पार्थे कुत्सनार्थे च भवति तस्य रूपं दत्तं लिट्यति नाम कण्वादिभ्यो यकि सति लिट्य इति धातुः अत्र जायते रूपाणि वदामः लिट्यति लिट्यतः लिट्यन्ति लिट्यसि लिट्यथः लिट्यथ लिट्यामि लिट्यावः लिट्यामः यस्य हलः स्मर्तव्यः आर्धधातुकेषु लिटि क्रीं लिटि लिटाञ्चकार लिटाञ्चकृतुः लिटाञ्चक्रुः लिटाञ्चकर्थ लिटाञ्चकृतुः लिटाञ्चक्र लिटाञ्चकार लिटाञ्चक्र लिटाञ्चकृव लिटाञ्चकृम भूलिटि लिटां बभूव लिटां बभूवतुः लिटां बभूवुः लिटां बभूविथ लिटां बभूवतुः लिटां बभूव लिटां बभूव लिटां बभूविव लिटां बभूविम असिलिटि लिटामास लिटामासतुः लिटामासुः लिटामासिथ लिटामासतुः लिटामास लिटामास लिटामासिव लिटामासिम लुटि लिटिता लिटितारो लिटितारः लिटितासि लिटितास्थः लिटितास्थ लिटितास्मि लिटितास्वः लिटितास्म लृटि लिटिष्यति लिटिष्यतः लिटिष्यन्ति लिटिष्यसि लिटिष्यतः लिटिष्यथ लिटिष्यामि लिटिष्यावः लिटिष्याम लोटि लिट्यतु लिट्यतात् लिट्यतां लिट्यन्तु लिट्य लिट्यतात् लिट्यतं लिट्यत लिट्यानि लिट्याव लिट्यामलङि अलिट्यत् अलिट्यताम् अलिट्यन् अलिट्यः अलिट्यतम् अलिट्यत अलिट्यम् अलिट्याव अलिट्याम विध्रिङि लिट्येत् लिट्येतां लिट्येयुः लिट्येः लिट्येतं लिट्येत लिट्येयं लिट्येव लिट्येम आशिलिङि लिट्यात् लिट्यास्तान् लिट्यासुः लिट्याः लिट्यास्तन् लिट्यास्त लिट्यासन् लिट्यास्व लिट्यास्मनुङि अलिटीत् अलिटिष्टाम् अलिटिषुः अलिटीः अलिटिष्टम् अलिटिष्ट अलिटिषम् अलिटिष्व अलिटिष्म लृटि क्षन्तवे लृङि अलिटिष्यत् अलिटिष्यताम् अलिटिष्यन् अलिटिष्यः अलिटिष्यतम् अलिटिष्यत अलिटिष्यम् अलिटिष्याव अलिटिष्याम अग्रे धातुः भवति लाट् जीवने जीवनार्थकः एषः धातुः भवति अत्रापि यकि परतः लाट्या इति धातुः सम्पद्यते यगन्तः तत्र लिटि क्षन्तव्य लटि लाट्यति लाट्यतः लाट्यन्ति लाट्यसि लाट्यथः लाट्यथ लाट्यामि लाट्यावः लाट्यामः लिटि क्रीं लिटि लाटाञ्चकार लाटाञ्चक्रतुः लाटाञ्चक्रुः लाटाञ्चकर्थ लाटाञ्चक्रतुः लाटाञ्चक्र लाटाञ्चकार लाटाञ्चक्र लाटाञ्चक्रिव लाटाञ्चक्रिम भूलिटि लाटां बभूव लाटां बभूवतुः लाटां बभूवुः लाटां बभूविथ लाटां बभूवथुः लाटां बभूव लाटां बभूव लाटां बभूविव लाटां बभूविम असिलिटि लाटामास लाटामासतुः लाटामासुः लाटामासिथ लाटामासतुः लाटामास लाटामास लाटामासिव लाटामासिं लुटि लाटिता लाटितारो लाटितारः लाटितासि लाटितास्थः लाटितास्थ लाटितास्मि लाटितास्वः लाटितास्म लृटि लाटिष्यति लाटिष्यतः लाटिष्यन्ति लाटिष्यसि लाटिष्यत्थः लाटिष्यथः लाटिष्यामि लाटिष्यावः लाटिष्याम लोटि लाट्यतु लाट्यतात् लाट्यतां लाट्यन्तु लाट्य लाट्यतात् लाट्यतं लाट्यत लाट्यानि लाट्याव लाट्यामलङि अलाट्यत अलाट्यताम् अलाट्यन् अलाट्यः अलाट्यतम् अलाट्यत अलाट्यम् अलाट्याव अलाट्याम विध्रिङि लाट्येत् लाट्येतां लाट्येयुः लाट्येः लाट्येतं लाट्येत लाट्येयं लाट्येव लाट्येम आशिलिङि लाट्यात् लाट्यास्तान् लाट्यासुः लाट्याः लाट्यास्तन् लाट्यास्त लाट्यासन् लाट्यास्व लाट्यास्मन् लङि क्षन्तव्य लुङि अलाटीत् अलाटिष्टाम् अलाटिषुः अलाटीः अलाटिष्टम् अलाटिष्ट अलाटिषम् अलाटिष्व अलाटिष्मन् लृङि अलाटिष्यत् अलाटिष्यताम् अलाटिष्यन् अलाटिष्यः अलाटिष्यतम् अलाटिष्यत अलाटिष्यम् अलाटिष्याव अलाटिष्याम समीचीनम् अग्रे अस्ति हृणीं रोषणे लज्जायां च ङित् अस्ति अतः आत्मनेपदप्रयोगाः एव अत्र द्रष्टव्याः सम्यक् हृणी यकि
हृणीय इति धातुः भवति अस्य लटि हृणीयते हृणीयेते हृणीयन्ते हृणीयसे हृणीयेथे हृणीयद्वे हृणीये हृणीयावहे हृणीयामहे क्रीडति हृणीयाञ्चक्रे हृणीयाञ्चक्राते हृणीयाञ्चक्रिरे हृणीयाञ्चकृषे हृणीयाञ्चक्राते हृणीयाञ्चकृड्वे हृणीयाञ्चक्रे हृणीयाञ्चकृवहे हृणीयाञ्चकृमहे भुरिटि हृणीयां बभूव हृणीयां बभूवतुः हृणीयां बभूवुः हृणीयां बभूविथ हृणीयां बभूवतुः हृणीयां बभूव हृणीयां बभूव हृणीयां बभूविव हृणीयां बभूविम ततः असिलिटि हृणीयामास हृणीयामासतुः हृणीयामासुः हृणीयामासिथ हृणीयामासतुः हृणीयामास हृणीयामास हृणीयामासिव हृणीयामासिम ततः लुटि तत्रापि लुटि हृणीयिता हृणीयितारो हृणीयितारः हृणीयितासे हृणीयितासाथे हृणीयिताद्वे हृणीयिताहे हृणीयितास्वहे हृणीयितास्महे लृटि हृणीयिष्यते हृणीयिष्यते हृणीयिष्येते हृणीयिष्यन्ते हृणीयिष्यसे हृणीयिष्येथे हृणीयिष्यद्वे हृणीयिष्ये हृणीयिष्यावहे हृणीयिष्यामहे ततः लोटि हृणीयतां हृणीयेतां हृणीयन्तां हृणीयस्व हृणीयेथां हृणीयध्वं हृणीयै हृणीयावहै हृणीयामहै ततः लङि अहृणीयत अहृणीयेताम् अहृणीयन्त अहृणीयथाः अहृणीयेथाम् अहृणीयध्वम् अहृणीये अहृणीयावहि अहृणीयामहि विधिलिङि हृणीयेता हृणीययातां हृणीयेरन् हृणीयेथाः हृणीययाथां हृणीयेध्वं हृणीयेय हृणीयेवहि हृणीयेमहि लृङि हृणीयीषीष्ट हृणीषीया क्षन्तव्य आशिलिङ् हृणीषीष्ट हृणीषीयास्तां हृणीषीरन् हृणीषीष्ठाः हृणीषीयास्तां हृणीषीढ्वं हृणीषीय हृणीषीवहि हृणीषीमहि ततः लुङि अहृणीष्ट अहृणीषाताम् अहृणीषत अहृणीष्ठाः अहृणीषाथाम् अहृणीढ्वम् अहृणीषि अहृणीष्वहि अहृणीष्महि लृङि अहृणीष्यत अहृणीष्येताम् अहृणीष्यन्त अहृणीष्यथाः अहृणीष्येथाम् अहृणीष्यध्वम् अहृणीष्ये अहृणीष्यावहे वहि अहृणीष्यामहि समीचीनम् अग्रे अस्ति धातुः तत्र महीं पूजायाम् इति महीयते पूजां लभते इत्यर्थः समीचीनम् अतः अत्रापि आत्मनेपदपक्षे एव रूपाणि द्रष्टव्यानि समीचीनम् अस्तु अत्र लटि परस्मैपदपक्षे नाम महीय इति धातुः भवति यगन्तः महीयते महीयेते महीयन्ते महीयसे महीयेथे महीयद्वे महीये महीयावहे महीयामहे ततः लिटि क्रीडिटि महीयाञ्चक्रे महीयाञ्चक्राते महीयाञ्चक्रिरे महीयाञ्चक्रिषे महीयाञ्चक्राते महीयाञ्चक्रिड्वे महीयाञ्चक्रे महीयाञ्चक्रिवहे महीयाञ्चक्रिमहे बहुरिटि महीयां बभूव महीयां बभूवतः बभूवतुः महीयां बभूवुः महीयां बभूविथ महीयां बभूवतुः महीयां बभूव महीयां बभूव महीयां बभूविव महीयां बभूविम समीचीनं ततः आम् असिलिटि महीयामास महीयामासतुः महीयामासुः महीयामासिथ महीयामासतुः महीयामास महीयामास महीयामासिव महीयामासिम लुटि महीयिता महीयितारो महीयितारः महीयितासे महीयितासाथे महीयिताद्वे महीयिताहे महीयितास्वहे महीयितास्महे लृटि महीयिष्यते महीयिष्येते महीयिष्यन्ते महीयिष्यसे महीयिष्येथे महीयिष्यद्वे महीयिष्ये महीयिष्यावहे महीयिष्यामहे लोटि महीयतां महीयेताम् श्रूयते खलु एकं सूत्रम् एकं वाक्यं सरस्वतीश्रुतिमहती महीयतां तत् एतेन नाम कण्वादि गणस्थधातुना सिद्ध्यति सः धातुः अस्तु महीयतां महीयेतां महीयन्तां महीयस्व महीयेथां महीयध्वं महीयै महीयावहै महीयामहै ततः लङि अमहीयत अमहीयेताम् अमहीयन्त अमहीयथाः अमहीयेथाम् अमहीयध्वम् अमहीये अमहीयावहि अमहीयामहि विधिलिङि महीयेत महीयेयातां महीयेरन् महीयेथाः महीयेयाथां महीयेध्वं महीयेय महीयेवहि महीयेमहि आशिलिङि महीयीषीष्ट महीयीषीयास्तां महीयीषीरन् महीयीषीष्ठाः महीयीषीयास्तां महीयीषीढ्वं महीयीषीय महीयीषीवहि महीयीषीमहि ततः आम् लुङि नैव सत्यं लुङि अमहीष्ट अमहीषाताम् अमहीषत अमहीष्ठाः अमहीषाथाम् अमहीढ्वम् अमहीषि अमहीष्वहि अमहीष्महि ततः लृङि अमहीष्यत
अमहीष्येताम् अमहीष्यन्त अमहीष्यथाः अमहीष्येथाम् अमहीष्यध्वम् अमहीष्ये अमहीष्यावहि अमहीष्यामहि इति इमानि रूपाणि भवन्ति। पूजां लभते इत्यर्थः इति उक्तं खलु। अग्रे अस्ति धातुः रेखा श्लाघासादनयोः। श्लाघार्थे आसादनार्थे, आसादनं नाम तत्र व्यथनं। ततः अस्य रूपाणि वदामः। अत्र यन्तः रेखाय इति धातुः भवति। सम्यक्। अत्र तु परस्मैपदरूपाणि एव। लटि रेखायति रेखायतः रेखायन्ति रेखायसि रेखायथः रेखायथ रेखायामि रेखायावः रेखायामः। लिटि क्रीडिटि रेखायाञ्चकार रेखायाञ्चक्रतुः रेखायाञ्चक्रुः रेखायाञ्चक्रथ रेखायाञ्चक्रतुः रेखायाञ्चक्र रेखायाञ्चकार रेखायाञ्चक्र रेखायाञ्चकृ रेखायाञ्चकृम। भूलिटि रेखायां बभूव रेखायां बभूवतुः रेखायां बभूवुः रेखायां बभूविथ रेखायां बभूवथुः रेखायां बभूव रेखायां बभूव रेखायां बभूविव रेखायां बभूविम। असिलिटि रेखायामास रेखायामासतुः रेखायामासुः रेखायामासिथ रेखायामासतुः रेखायामास रेखायामास रेखायामासिव रेखायामासिम। लुटि रेखाजिता रेखाजितारौ रेखाजितारः रेखाजितासि रेखाजितास्थः रेखाजितास्थः रेखाजितास्मि रेखाजितास्वः रेखाजितास्म। लृटि रेखायिष्यति रेखायिष्यतः रेखायिष्यन्ति रेखायिष्यसि रेखायिष्यथः रेखायिष्यथ रेखायिष्यामि रेखायिष्यावः रेखायिष्यामः। लोटि रेखायतु रेखायतात् रेखायतां रेखायन्तु रेखाय रेखायतात् रेखायतं रेखायत रेखायाणि रेखायाव रेखायाम। लङि अरेखायत् अरेखायताम् अरेखायन् अरेखायः अरेखायतम् अरेखायत अरेखायम् अरेखायव अरेखायाम। विधिनि रेखायेत् रेखायेतां रेखायेयुः रेखायेः रेखायेतं रेखायेत रेखायेयं रेखायेव रेखायेम। आशीलिङ्गे रेखाय्यात् रेखाय्यास्तां रेखाय्यासुः रेखाय्याः रेखाय्यास्तन् रेखाय्यास्त रेखाय्यासन् रेखाय्यास्व रेखाय्यास्म। लुङि अरेखायीत् अरेखायिष्टम् अरेखायिषुः अरेखायीः अरेखायिष्टम् अरेखायिष्ट अरेखायिषम् अरेखायिष्व अरेखायिष्म। लृङि अरेखायिष्यत् अरेखायिष्यताम् अरेखायिष्यन् अरेखायिष्यः अरेखायिष्यतम् अरेखायिष्यत अरेखायिष्यम् अरेखायिष्याव अरेखायिष्याम इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे धातुः अस्ति द्रवस् परितापपरिचरणयोः इति अर्थे भवति। परिचरणं नाम सेवा। सम्यक् अस्य रूपाणि वदामः। तत्र यकि द्रवस्य इति धातुः सिद्धो भवति। रूपाणि वदामः। तत्र लटि द्रवस्य द्रवस्यतः द्रवस्यन्ति द्रवस्यसि द्रवस्यथः द्रवस्यथ द्रवस्यामि द्रवस्यावः द्रवस्यामः। लिटि तु द्रवसाञ्चकार द्रवसाञ्चक्रतुः द्रवसाञ्चक्रुः द्रवसाञ्चक्रथ द्रवसाञ्चक्रतुः द्रवसाञ्चक्र द्रवसाञ्चकार द्रवसाञ्चक्र द्रवसाञ्चकृव द्रवसाञ्चकृम। भूलिटि द्रवसां बभूव द्रवसां बभूवतुः द्रवसां बभूवुः द्रवसां बभूविथ द्रवसां बभूवथुः द्रवसां बभूव द्रवसां बभूव द्रवसां बभूविव द्रवसां बभूविम। असिलिटि द्रवसामास द्रवसामासतुः द्रवसामासुः द्रवसामासिथ द्रवसामासतुः द्रवसामास द्रवसामास द्रवसामासिव द्रवसामासिम। लुटि द्रवसिता द्रवसितारौ द्रवसितारः द्रवसितासि द्रवसितास्थः द्रवसितास्थः द्रवसितास्मि द्रवसितास्वः द्रवसितास्म। लृटि द्रवसिष्यति द्रवसिष्यतः द्रवसिष्यन्ति द्रवसिष्यसि द्रवसिष्यथः द्रवसिष्यथ द्रवसिष्यामि द्रवसिष्यावः द्रवसिष्यामः। लोटि द्रवस्यतु द्रवस्यतात् द्रवस्यतां द्रवस्यन्तु द्रवस्य द्रवस्यतात् द्रवस्यतं द्रवस्यत द्रवस्यानि द्रवस्याव द्रवस्याम। लङि अद्रवस्यत् अद्रवस्यताम् अद्रवस्यन् अद्रवस्यः अद्रवस्यतम् अद्रवस्यत अद्रवस्यम् अद्रवस्याव अद्रवस्याम। विधिनि द्रवस्येत् द्रवस्येतां द्रवस्येयुः द्रवस्येः द्रवस्येतं द्रवस्येत द्रवस्येयं द्रवस्येव द्रवस्येम। आशीलिङ्गि द्रवस्यात् द्रवस्यास्तां द्रवस्यासुः द्रवस्याः द्रवस्यास्तं द्रवस्यास्त द्रवस्यासं द्रवस्यास्ता द्रवस्यासं द्रवस्यास्व द्रवस्यास्म। लङि अद्रवसीत् अद्रवसिष्टाम् अद्रवसिषुः अद्रवसीः अद्रवसिष्टम् अद्रवसिष्ट अद्रसविषम् अद्रसविश्व अद्रसविष्म। अद्रवसिषम् अद्रवसिष्व अद्रवसिष्म इति उत्तमपुरुषे। लृङि अद्रवसिष्यत् अद्रवसिष्यताम् अद्रवसिष्यन् अद्रवसिष्यः अद्रवसिष्यतम् अद्रवसिष्यत अद्रवसिष्यम् अद्रवसिष्याव अद्रवसिष्याम इति अत्र रूपाणि भवन्ति। अग्रे उच्यते तिरस् अन्तर्धौ इत्युच्यते। तत्र यकि तिरस्य इति धातुः जायते। तिरः इति अव्ययमपि भवति। असकृतस्माभिः पूर्वं बहुधा पठितं वर्तते। अस्तु तत्र लटि तिरस्यति तिरस्यतः तिरस्यन्ति तिरस्यसि तिरस्यथः तिरस्यथ तिरस्यामि तिरस्यावः तिरस्यामः। लिटि तिरसाञ्चकार तिरसाञ्चक्रतुः तिरसाञ्चक्रुः तिरसाञ्चकर्थ तिरसाञ्चक्रतुः तिरसाञ्चक्र तिरसाञ्चकार तिरसाञ्चक्र तिरसाञ्चकृव तिरसाञ्चकृम। भूलिटि
तिरसां बभूव तिरसां बभूवतुः तिरसां बभूवुः तिरसां बभूविथ तिरसां बभूवतुः तिरसां बभूव तिरसां बभूव तिरसां बभूविव तिरसां बभूविम असिरिटि तिरसामास तिरसामासतुः तिरसामासुः तिरसामासिथ तिरसामासतुः तिरसामास तिरसामास तिरसामासिव तिरसामासिम लुटि तिरसिता तिरसितारौ तिरसितारः तिरसितासि तिरसितास्थः तिरसितास्थ तिरसितास्मि तिरसितास्वः तिरसितास्मः लृटि तिरसिष्यति तिरसिष्यतः तिरसिष्यन्ति तिरसिष्यसि तिरसिष्यथः तिरसिष्यथः तिरसिष्यामि तिरसिष्यावः तिरसिष्यामः लोटि तिरस्यतु तिरस्यता तिरस्यतां तिरस्यन्तु तिरस्य तिरस्यता तिरस्यतं तिरस्यत तिरस्यानि तिरस्याव तिरस्याम लङि अतिरस्यत् अतिरस्यताम् अतिरस्यन् अतिरस्यः अतिरस्यतम् अतिरस्यत अतिरस्यम् अतिरस्याव अतिरस्याम विधिलिङि तिरस्येत् तिरस्येतां तिरस्येयुः तिरस्येः तिरस्येतं तिरस्येत तिरस्येयं तिरस्येव तिरस्येम आशिलिङि तिरस्यात् तिरस्यास्तां तिरस्यासुः तिरस्याः तिरस्यास्तं तिरस्यास्त तिरस्यासन् तिरस्यास्व तिरस्यास्म लुङि अतिरसीत् अतिरसिष्टाम् अतिरसिषुः अतिरसीः अतिरसिष्टम् अतिरसिष्ट अतिरसिषम् अतिरसिष्व अतिरसिष्म लृङि अतिरसिष्यत् अतिरसिष्यताम् अतिरसिष्यन् अतिरसिष्यः अतिरसिष्यतम् अतिरसिष्यत अतिरसिष्यम् अतिरसिष्याव अतिरसिष्याम सम्यक् अग्रे धातुः भवति अगदनिरोगत्वे अगद्य इति धातुः अत्र सम्पद्यते रूपाणि कथयामः अगद्यति अगद्यतः अगद्यन्ति अगद्यसि अगद्यथः अगद्यथः अगद्यामि अगद्यावः अगद्यामः लुटि क्षन्तव्य लिटि क्रीन्टि अगदाञ्चकार अगदाञ्चक्रतुः अगदाञ्चक्रुः अगदाञ्चकर्थ अगदाञ्चक्रतुः अगदाञ्चक्र अगदाञ्चकार अगदाञ्चकर अगदाञ्चकृप अगदाञ्चक्रम भूरिटि अगदां बभूव अगदां बभूवतुः अगदां बभूवुः अगदां बभूविथ अगदां बभूवथुः अगदां बभूव अगदां बभूव अगदां बभूविव अगदां बभूविम असिलिटि अगदामास अगदामासतुः अगदामासुः अगदामासिथः अगदामासतुः अगदामास अगदामास अगदामासिव अगदामासिम लुटि अगदिता अगदितारौ अगदितारः अगदितासि अगदितास्थः अगदितास्थ अगदितास्मि अगदितास्वः अगदितास्म लृटि अगदिष्यति अगदिष्यतः अगदिष्यन्ति अगदिष्यसि अगदिष्यथः अगदिष्यथः अगदिष्यामि अगदिष्यावः अगदिष्यामः लोटि अगद्यतु अगद्यतात् अगद्यताम् अगद्यन्तु अगद्य अगद्यतात् अगद्यतम् अगद्यत अगद्यानि अगद्याव अगद्याम लङि आगद्यत् आगद्यताम् आगद्यन् आगद्यः आगद्यतम् आगद्यत आगद्यम् आगद्याव आगद्याम विधिनिः अगद्येत अगद्येताम् अगद्येयुः अगद्येः अगद्येतम् अगद्येत अगद्येयम् अगद्येव अगद्येम ततः आशिलिङि अगद्यात् अगद्यास्ताम् अगद्यासुः अगद्याः अगद्यास्तम् अगद्यास्त अगद्यासम् अगद्यास्व अगद्यास्म लुङि आगदीत् आगदिष्टाम् आगदिषुः आगदीः आगदिष्टम् आगदिष्ट आगदिशम् आगदिष्व आगदिष्म लृङि आगदिष्यत् आगदिष्यताम् आगदिष्यन् आगदिष्यः आगदिष्यतम् आगदिष्यत आगदिष्यम् आगदिष्याव आगदिष्याम ततः अग्रे उर्स् बलार्थः उरस्यति बलवान् भवति इत्यर्थः रूपाणि कथयामः उरस्यति उरस्यतः उरस्यन्ति उरस्यति उरस्यसि उरस्यथः उरस्यथ उरस्यामि उरस्यावः उरस्यामः इति लटि लिटि क्रीन् लिटि उरसाञ्चकार उरसाञ्चक्रतुः उरसाञ्चक्रुः उरसाञ्चक्रथः उरसाञ्चक्रथुः उरसाञ्चक्र उरसाञ्चकार उरसाञ्चक्र उरसाञ्चकृप उरसाञ्चक्रिम भूरिटि उरसां बभूव उरसां बभूवतुः उरसां बभूवुः उरसां बभूविथ उरसां बभूवथुः उरसां बभूव उरसां बभूव उरसां बभूविव उरसां बभूविम असिरिटि उरसामास उरसामासतुः उरसामासुः उरसामासिथ उरसामासतुः उरसामास उरसामास उरसामासिव उरसामासिमः ततः लुटि उरसिता उरसितारो उरसितारः उरसितासि उरसितास्थः उरसितास्थ उरसितास्मि उरसितास्वः उरसितास्मः लृटि उरसिष्यति उरसिष्यतः उरसिष्यन्ति उरसिष्यसि उरसिष्यथः उरसिष्यथः उरसिष्यामि उरसिष्यावः उरसिष्यामः लोटि उरस्यतु उरस्यतात् उरस्यताम् उरस्यन्तु उरस्य उरस्यतात् उरस्यतम् उरस्यत उरस्यानि उरस्याव उरस्याम लङि औरस्यत् औरस्यताम् औरस्यन् औरस्यः औरस्यतम् औरस्यत औरस्यम् औरस्याव औरस्याम विधिनिः उरस्येत् उरस्येताम् उरस्येयुः उरस्येः उरस्येतम् उरस्येत उरस्येयम् उरस्येव उरस्येम आशिलिङि उरस्यात् उरस्यास्ताम् उरस्यासुः उरस्याः उरस्यास्तम् उरस्यास्त उरस्यासम् उरस्यास्व उरस्यास्म लङि क्षन्तव्य लुङि औरसीत् औरसिष्टाम् औरसिषुः औरसीः औरसिष्टम् औरसिष्ट औरसिषम् औरसिष्व औरसिष्म लृङि औरसिष्यत् औरसिष्यताम् औरसिष्यन् औरसिष्यः औरसिष्यतम् औरसिष्यत औरसिष्यम् औरसिष्याव औरसिष्याम ततः अग्रे धातुः दृश्यते तारणगतौ यकि तरण्य इति धातुः जायते अत्यर्थकः तत्र लटि तरण्यति तरण्यतः तरण्यन्ति तरण्यसि तरण्यथः तरण्यथ तरण्यामि तरण्यावः तरण्यामः
लिटि तरणाञ्चकार तरणाञ्चक्रतुः तरणाञ्चक्रुः तरणाञ्चकर्थ तरणाञ्चक्रतुः तरणाञ्चक्र तरणाञ्चकार तरणाञ्चक्र तरणाञ्चकृप तरणाञ्चक्रम भूलिटि तरणां बभूव तरणां बभूवतुः तरणां बभूवुः तरणां बभूविथ तरणां बभूवथुः तरणां बभूव तरणां बभूव तरणां बभूविव तरणां बभूविम असिलिटि तरणामास तरणामासतुः तरणामासुः तरणामासिथ तरणामासतुः तरणामास तरणामास तरणामासिव तरणामासिम लुटि तरणिता तरणितारो तरणितारः तरणितासि तरणितास्थः तरणितास्थ तरणितास्मि तरणितास्वः तरणितास्मः लृटि तरणिष्यति तरणिष्यतः तरणिष्यन्ति तरणिष्यसि तरणिष्यत्थः तरणिष्यतः तरणिष्यामि तरणिष्यावः तरणिष्यामः लोटि तरण्यतु तरण्यता तरण्यतां तरण्यन्तु तरण्यतरण्यता तरण्यतं तरण्यत तरण्यानि तरण्याव तरण्याम लङि अतरण्यत अतरण्यताम् अतरण्यन् अतरण्यः अतरण्यतम् अतरण्यत अतरण्यम् अतरण्याव अतरण्याम विधिनि तरण्ये तरण्येतां तरण्येयुः तरण्येः तरण्येतं तरण्येत तरण्येयं तरण्येव तरण्यमाशिलिः तरण्यात् तरण्यास्तां तरण्यासुः तरण्याः तरण्यास्तं तरण्यास्ततरण्यासं तरण्यास्वतरण्यास्मन् लुङि अतरणीत् अतरणिष्टाम् अतरणीषुः अतरणीः अतरणिष्टम् अतरणिष्ट अतरणिषम् अतरणिष्व अतरणिष्म लृङि अतरणिष्यत् अतरणिष्यताम् अतरणिष्यन् अतरणिष्यः अतरणिष्यतम् अतरणिष्यत अतरणिष्यम् अतरणिष्याव अतरणिष्याम सम्यक् अग्रे अस्ति धातुः पयस् प्रसृतौ इति प्रसारः तस्मिन् अर्थे अस्य यकि पयस्य इति धातुः भवति अस्य रूपाणि कथयामः लटि पयस्यति पयस्यतः पयस्यन्ति पयस्यसि पयस्यत्थः पयस्यथ पयस्यामि पयस्यावः पयस्यामः लिटि क्रीलिटि पयसाञ्चकार पयसाञ्चक्रतुः पयसाञ्चक्रुः पयसाञ्चक्रथ पयसाञ्चक्रतुः पयसाञ्चक्र पयसाञ्चकार पयसाञ्चक्र पयसाञ्चक्रुः पयसाञ्चक्रुः भूलिटि पयसां बभूव पयसां बभूवतुः पयसां बभूवुः पयसां बभूविथ पयसां बभूवथुः पयसां बभूव पयसां बभूव पयसां बभूविव पयसां बभूविम असिलिटि पयसामास पयसामासतुः पयसामासुः पयसामासिथ पयसामासथुः पयसामास पयसामास पयसामासिव पयसामासिम लुटि पयसिता पयसितारो पयसितारः पयसितासि पयसितास्थः पयसितास्थ पयसितास्मि पयसितास्वः पयसितास्मः लुटि पयसिष्यति पयसिष्यतः पयसिष्यन्ति पयसिष्यसि पयसिष्यथः पयसिष्यथः पयसिष्यामि पयसिष्यावः पयसिष्यामः लोटि पयस्यतु पयस्यतात पयस्यतां पयस्यन्तु पयस्य पयस्यतात पयस्यतं पयस्यत पयस्यानि पयस्याव पयस्याम लङि अपयस्यत अपयस्यत् अपयस्यताम् अपयस्यन् अपयस्यः अपयस्यतम् अपयस्यत अपयस्यम् अपयस्याव अपयस्याम विधिलिङि पयस्येत् पयस्येतां पयस्येयुः पयस्येः पयस्येतं पयस्येत पयस्येयं पयस्येव पयस्येम आशिलिङि पयस्यात् पयस्यास्तां पयस्यासुः पयस्याः पयस्यास्तं पयस्यास्त पयस्यासं पयस्यास्व पयस्यास्म लुङि अपयसीत् अपयसिष्टाम् अपयसिषुः अपयसीः अपयसिष्टम् अपयसिष्ट अपयसिषम् अपयसिष्व अपयसिष्म लृङि अपयसिष्यत् अपयसिष्यताम् अपयसिष्यन् अपयसिष्यः अपयसिष्यतम् अपयसिष्यत अपयसिष्यम् अपयसिष्याव अपयसिष्याम समीचीनम् अग्रे धातुः दृश्यते सम्भूयस् प्रभूतभावे इति प्रभूततया नाम अधिकतया भवने अर्थे अयं धातुः भवति सम्भूयस्य इति यगन्तः धातुः अत्र भवति अस्य रूपाणि वदामः तत्र लटि क्षन्तव्यः तत्र लटि सम्भूयस्यति सम्भूयस्यन्ति सम्भूयस्य क्षन्तव्यः पुनः वदामि सम्भूयस्यति सम्भूयस्यतः सम्भूयस्यन्ति सम्भूयस्यसि सम्भूयस्यतः सम्भूयस्यन्ति सम्भूयस्यामि सम्भूयस्यावः सम्भूयस्यामः लिटि अत्रापि तदेव यस्य हलः पूर्वत् भवति सम्भूयसाञ्चकार सम्भूयसाञ्चक्रतुः सम्भूयसाञ्चक्रुः सम्भूयसाञ्चकर्थ सम्भूयसाञ्चकर्थ चक्रतुः सम्भूयसाञ्चक्र सम्भूयसाञ्चकार सम्भूयसाञ्चक्र सम्भूयसाञ्चकृ सम्भूयसाञ्चक्रम भूलिटि सम्भूयसां बभूव सम्भूयसां बभूवतुः सम्भूयसां बभूवुः सम्भूयसां बभूविथ सम्भूयसां बभूवतुः सम्भूयसां बभूव सम्भूयसां बभूव सम्भूयसां बभूविव सम्भूयसां बभूविम असिलिटि सम्भूयसामास सम्भूयसामासतुः सम्भूयसामासुः सम्भूयसामासिथ सम्भूयसामासथुः सम्भूयसामास सम्भूयसामास सम्भूयसामासिव सम्भूयसामासिम लुटि सम्भूयसिता सम्भूयसितारौ सम्भूयसितारः सम्भूयसितासि सम्भूयसितास्थः सम्भूयसितास्थ सम्भूयसितास्मि सम्भूयसितास्व सम्भूयसितास्म लृटि
संभूय शिष्यति संभूय शिष्यतः संभूय शिष्यन्ति संभूय शिष्यसि संभूय शिष्यथः संभूय शिष्यथा संभूय शिष्यामि संभूय शिष्यावः संभूय शिष्यामः लोटि संभूयस्यतु संभूयस्यतु संभूयस्यतां संभूयस्यन्तु संभूयस्य संभूयस्यत्तं संभूयस्यत संभूयस्यानि संभूयस्याव संभूयस्याम लङि असंभूयस्यत् असंभूयस्यताम् असंभूयस्यन् असंभूयस्यः असंभूयस्यतम् असंभूयस्यत असंभूयस्यम् असंभूयस्याव असंभूयस्याम विधिनि संभूयस्येत् संभूयस्येतां संभूयस्येयुः संभूयस्येः संभूयस्येतं संभूयस्येत संभूयस्येयं संभूयस्येव संभूयस्येम ततः अग्रे आशीर्लिङ्गे संभूयस्यात् संभूयस्यास्तां संभूयस्यासुः संभूयस्याः संभूयस्यास्तं संभूयस्यास्त संभूयस्यासं संभूयस्यास्व संभूयस्यास्म लुङि असंभूयसीत असंभूयसिष्टाम् असंभूयसिषुः असंभूयसीः असंभूयसिष्टम् असंभूयसिष्ट असंभूयसिषम् असंभूयसिष्व असंभूयसिष्म लृङि असंभूयशिष्यत् असंभूयशिष्यताम् असंभूयशिष्यन् असंभूयशिष्यः असंभूयशिष्यतम् असंभूयशिष्यत असंभूयशिष्यम् असंभूयशिष्याव असंभूयशिष्याम इमानि रूपाणि अत्र भवन्ति अन्तिमः धातुः पठ्यमानः अस्ति अग्रे अम्बर संवर सम्भरणेनैव धातुद्वयमस्ति अम्बर इति एकं वर्तते संवर इति अपरं वर्तते कस्मिन् अर्थे सम्भरणार्थे वर्तते सम्यक्तया समीचीनतया आच्छादनं सम्भरणम् इति वक्तुं शक्यते अन्ये विविधाः अर्थाः कोशेषु द्रष्टव्यः अस्तु अम्बर एतस्मात् यकि अतो लोपे सति अम्बर्य इति धातुः भवति अस्य लटि अम्बर्यति अम्बर्यतः अम्बर्यन्ति अम्बर्यसि अम्बर्यथः अम्बर्यथ अम्बर्यामि अम्बर्यावः अम्बर्यामः लिटि क्रीलिटि अम्बराञ्चकार अम्बराञ्चक्रतुः अम्बराञ्चक्रुः अम्बराञ्चकर्थः अम्बराञ्चक्रतुः अम्बराञ्चक्र अम्बराञ्चकार अम्बराञ्चक्र अम्बराञ्चकृव अम्बराञ्चक्रम भूलिटि अम्बराम्बभुव अम्बराम्बभुवतुः अम्बराम्बभूवुः अम्बराम्बभूविध अम्बराम्बभूवतुः अम्बराम्बभूव अम्बराम्बभूव अम्बराम्बभूविव अम्बराम्बभूविम असिलिटि अम्बरामासा अम्बरामासतुः अम्बरामासुः अम्बरामासिध अम्बरामासतुः अम्बरामासा अम्बरामासा अम्बरामासिव अम्बरामासिम लुटि अम्बरिता अम्बरितारो अम्बरितारः अम्बरितासि अम्बरितास्तः अम्बरितास्थ अम्बरितास्मि अम्बरितास्वः अम्बरितास्म लृटि अम्बरिष्यति अम्बरिष्यतः अम्बरिष्यन्ति अम्बरिष्यसि अम्बरिष्यथः अम्बरिष्यथः अम्बरिष्यामि अम्बरिष्यावः अम्बरिष्यामः लोटि अम्बर्यतु अम्बर्यतात् अम्बर्यताम् अम्बर्यन्तु अम्बर्य अम्बर्यतात् अम्बर्यतम् अम्बर्यत अम्बर्याणि अम्बर्याव अम्बर्याम लङि आम्बर्यत् आम्बर्यताम् आम्बर्यन् आम्बर्यः आम्बर्यतम् आम्बर्यत आम्बर्यम् आम्बर्याव आम्बर्याम विधिलिङि अम्बर्येत् अम्बर्येताम् अम्बर्येयुः अम्बर्येः अम्बर्येतम् अम्बर्येत अम्बर्येयम् अम्बर्येप अम्बर्येम आशीलिङि अम्बर्यात् अम्बर्यास्ताम् अम्बर्यासुः अम्बर्याः अम्बर्यास्तम् अम्बर्यास्त अम्बर्यासम् अम्बर्यास्व अम्बर्यास्म लुङि आम्बरीत् आम्बरिष्टाम् आम्बरिषुः आम्बरीः आम्बरिष्टम् आम्बरिष्ट आम्बरिषम् आम्बरिष्व आम्बरिष्म लृङि आम्बरिष्यत् आम्बरिष्यताम् आम्बरिष्यन् आम्बरिष्यः आम्बरिष्यतम् आम्बरिष्यत आम्बरिष्यम् आम्बरिष्याव आम्बरिष्याम ततः अग्रे संवर इत्यस्मात् यकि अलोपे सति संवर्य इति धातुः जायते अर्थस्तु स एव सम्भरणार्थः लटिरूपाणि वदामः संवर्यति संवर्यतः संवर्यति क्षन्तव्य संवर्यति संवर्यतः संवर्यन्ति संवर्यसि संवर्यथः संवर्यथ संवर्यामि संवर्यावः संवर्यामः ततः लिटि क्रीलिटि संवराञ्चकार संवराञ्चक्रतुः संवराञ्चक्रुः संवराञ्चकर्थ संवराञ्चक्रतुः संवराञ्चक्र संवराञ्चकार संवराञ्चक्र संवराञ्चकृव संवराञ्चक्रव संवराञ्चकृम ततः असिलिटि संवरामासा संवरामासतुः संवरामासा संवरामासतुः संवरामासुः संवरामासिथ संवरामासतुः संवरामासा संवरामासा संवरामासिव संवरामासिम लुटि संवरिता संवरितारो संवरितारः संवरितासि संवरितास्थः संवरितास्थ संवरितास्मि संवरितास्वः संवरितास्म लृटि संवरिष्यति संवरिष्यतः संवरिष्यन्ति संवरिष्यसि संवरिष्यथः संवरिष्यथः संवरिष्यामि संवरिष्यावः संवरिष्यामः लोटि संवर्यतु संवर्यतात् संवर्यतां संवर्यन्तु संवर्य संवर्यतात् संवर्यतं संवर्यत संवर्याणि संवर्याव संवर्याम
लङि असंवर्यत् असंवर्यताम् असंवर्यन् असंवर्यः असंवर्यतम् असंवर्यत असंवर्यम् असंवर्याव असंवर्याम विधृङि संवर्येत् संवर्येतां संवर्येयुः संवर्येः संवर्येतं संवर्येत संवर्येयं संवर्येव संवर्येम आशिलिङि संवर्यात् संवर्यास्तां संवर्यासुः संवर्याः संवर्यास्तं संवर्यास्त संवर्यासं संवर्यास्व संवर्यास्म लुङि असंवरीत् असंवरिष्ठाम् असंवरिषुः असंवरीः असंवरिष्टम् असंवरिष्ट असंवरिषम् असंवरिष्व असंवरिष्म लृङि असंवरिष्यत् असंवरिष्यताम् असंवरिष्यन् असंवरिष्यः असंवरिष्यतम् असंवरिष्यत असंवरिष्यम् असंवरिष्याव असंवरिष्याम इति इमानि रूपाणि भवन्ति। अग्रे व्याख्याता कथयति आकृतिगणोऽयं मूले उक्तं खलु आकृतिगणोऽयं कथयति कण्ड्वादिरित्यर्थः नाम अस्य गणस्य धातूनां निश्चिता संख्या नास्ति अन्येऽपि धातवः प्रयोगानुसारमत्र अन्तर्भावयितुं शक्याः कथयति तेन दुवस् सन्दीपने इत्यादि संग्रहः समिधाग्निं दुवस्यते इति प्रयोगमपि दर्शयति इति भावः। अस्तु अग्रे कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदीव्याख्यायां बालमनोरमाख्यायां कण्ड्वादयः समाप्ताः। मूले च उक्तम् इति तिङन्ते कण्ड्वादिप्रकरणम् इति। एवञ्च मित्राणि कण्ड्वादिप्रकरणं लघीयः प्रकरणम् अस्य प्रकरणस्य सर्वेपि विषयाः अत्र सम्पन्नाः भवन्ति। अस्य प्रकरणस्य अन्तिमश्च पाठः अयम् अत्र सम्पन्नताङ्गतः। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अग्रिमप्रकरणम् आदाय अग्रिमप्रकरणं प्रत्ययमालाप्रकरणं भवति। अग्रिमे पाठे उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।